अथ रुद्राष्टाध्यायी अथ षडङ्गन्यासः। हरिः ॐ मनो ज्योतिर्जुखतामाज्यस्य बृहस्पतिर्जज्ञमिमन्तनो त्वरिष्टं जज्ञगुंसमिमन्दधातु विश्वे देवास इह मादयन्तामो प्रतिष्ठ। ॐ हृदयाय नमः। ॐ अबोध्यग्निः समिधा जनानां प्रतिधेनुमिवायति मुखाशं जह्वा इव प्रवयामुज्जिहानाः प्रभानवः सिस्रतेनागमच्छ। ॐ शिरसे स्वाहा। ॐ मूर्धानन्दिवो अरतिं पृथिव्या वैश्वानरमृत आजातमग्निं कविगुं सम्राजमतिथिं जनानामासन्नापात्रं जनयन्त देवाः। ॐ शिखायै वषट्। ॐ मर्माणि ते वर्मणाच्छादयामि सोमस्त्वा राजामृतेनानुवसाम उरोर्गरीयो वरुणस्ते कृणोतु जयन्तं त्वानुदेवा मदन्तु। ॐ कवचाय हुम्। ॐ विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो बाहुरुत विश्वतस्वात् सम्बाहुभ्यां दमति सम्पदत्रेर्द्या वा भूमि जनयन् देव एकः। ॐ नेत्रत्रयाय वौषट्। ॐ मानस्तोके तनये मान आयुखिमानो गोकुमानो अश्वेकुरीरिखः मानो वीरान् रुद्रभामिनो वधीर्हविक्मन्तः सदमित्वा हवामहे। ॐ अस्त्राय फट्। ध्यायेन्नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं वरशमृगवराभीतिहस्तं प्रसन्नं पद्मासीनं समन्तात्स्तुतममरगणैर्व्याघ्रकृत्यं वसानं विश्वाद्यं विश्वबीजं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रम्। ॐ श्रीगणेशाय नमः। हरिः ॐ मा गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे पशु मम आहमजानि गर्भधमा त्वमजासि गर्भधम् गायत्री दृष्टुजगत्यनुष्टुपङ्क्त्या सह बृहत्स्नेहा ककुप्सूचीभिः शम्यन्तु त्वा द्विपदाजाश्च त्रिपदास्त्रिपदाजाश्च षट्पदाः विच्छन्दाजाश्च सच्छन्दाः सूचीभिः शम्यन्तु त्वा सहस्तोमाः सहछन्दस आवृतः सह प्रमारिकयः सप्तदैव्याः पूर्वेकां पन्थामनुदृश्यधीरा अन्वालेभिरेरथयो नरस्मिन्न जज्जाग्रतो दूरमुदैति दैवं तदुसुप्तस्य तथैवैति दूरङ्गमञ्ज्योतिखाञ्ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु। येन कर्माण्यपसो मणिखिणो जज्ञे कृणवन्ति विदधे कुधीराः यदपूर्वं यक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु। यत्प्रज्ञानमुत चेतो धृतिश्च ज्योतिरन्तर्मृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु। येनेदं भूतं भुवनं भविष्यत्परिगृहीतममृतेन सर्वं येन यज्ञस्थायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु। यस्मिन् ऋचः सामजो गुंखि यस्मिन् प्रतिष्ठिता रथनाभाविवाराः यस्मिंश्चित्तगुं सर्वमूतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु। सुखारतिरस्मानिव जन्मनुख्यान्ये नीयते भीषुभिर्वाजिन इव यत्प्रतिष्ठं जदजिरञ्जविष्टं तन्मे मनः शिवसङ्कल्पमस्तु। हरिः ॐ मा सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिगुं सर्वतस्पृत्वात्यतिष्ठद्दशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यम् उतामृतत्वशेषानो जदन्येनातिरोहति एतावानस्य महिमातो ज्यायाश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदेत्पुरुषः पादोऽस्येह भवत्पुनः ततो विभवं विक्रामत्शासनानशने अभि ततो विराड जायत विराजो अधिपूरुषः स जातो अत्यरिच्यत पश्चात् भूमिमथो पुरः तस्माद्यज्ञा सर्वहुतः संवृतं मृगराज्यम् पशुंस्ताश्चक्रे वायुव्यानारण्या ग्राम्याश्च ये तस्माद्यज्ञा सर्वहुत ऋचः सामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्माद्यजुस्तस्मादजायत तस्मादस्वा अजायन्त ये केचो भयादतः गावो ह जज्ञिरे तस्मात् तस्माज्जाता अजावयः तं जज्ञं वरैः प्रोक्षन् पुरुषं जातमग्रतः तेन देवायजन्त साध्यादिकयस्य ये यत्पुरुषं यदधुः कथिताभ्यकल्पयन् मुखं किमस्यासीत् किं बाहू किमूरुपादा उच्येते। ब्राह्मणोऽस्य मुखमासीद् बाहूराजन्यः कृतः। ऊरु तदस्य जद्वेश्यः पद्व्यागुं शूद्रो अजायत। चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत। श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत। नाभ्या आसीदन्तरिक्षगुं शीर्णो द्यौः समवर्तत। पद्भ्यामूमृतिशः श्रोत्रात् तथा लोकान् अकल्पयन्। यत्पुरुषेण अभिगादेवाचिद्यमतन्वत। वसन्तोऽस्यासीदाज्यं ग्रीष्मैद्महाशरद्धभिः। सप्तास्यासन्परितस्त्रिः सप्तसमिधः कृताः। देवाजतियन्तन्वाना अवदनन् पुरुषं पशुम्। जज्ञेन जज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न। देहनाकं महिमानः सजन्त चत्र पूर्वे साध्याः सन्ति देवाः। अद्भ्यः संवृतः पृथिव्यैरसा च विश्वकर्मणः समवर्तताग्रे। तस्य तुष्टापि तद्रूपमेति तन्मर्त्यस्य देवत्वमाजानमग्रे। वेदाहमेतं पुरुषं महान्तमादित्यवर्णं तमसः परस्तात्। तमेव विदित्वा नान्यः पन्था विद्यते यनाय। प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते। तस्य योनिं परिपश्यन्ति धीरा तस्मिन् हतस्रुभुवनानि विश्वा। जो देवेभ्यात्पति जो देवानां पुरोहितः। पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्राह्मये। रुचं ब्राह्मं जनयन्तो देवाग्रे तद्ब्रुवन्न। यस्वैवं ब्राह्मणो विद्या तस्य देवा सन्वसे। श्रीश्च ते लक्ष्मीश्च पत्न्या बहोरात्रे पार्श्वे नक्षत्राणि रूपमसिनौ व्यात्तम्। ईषण्निखाणामुम्मयिखाण सर्वलोकम्मयिखाण। हरिः ओं मा आशुः शिशानो निकभो न भीमो घनाघनः क्षोभणशर्कणीनां सङ्क्रन्दनो निमिक एकवीरः शतपुंसेना चेत्साकमिन्द्रः। सङ्क्रन्दनेनानिमिकेण जिष्णुना जुत्कारेण दुष्यवनेन धृष्णुना। तदिन्द्रेण जयत तत्सह त्वं जुदो नर इकोऽस्तेन वृष्णा। स इकोऽसैः स निखङ्गिभिर्विसि सकुं सृष्टा सैद इन्द्रो गणेन। सकुं सृष्टजित्सोमपाबाहुः सर्दिग्रधन्वा प्रदीता विरस्ता। बृहस्पते परिदीयारतेन रक्षोहा मित्रा अपबाधमानः। प्रभञ्जन्सेनाः प्रमृडो जुधाजेन्नस्माकमित्यविधारथानां बलविजयास्तवीरः प्रवीरः सास्वान् वाजी सहमान उग्रः। अभिवीरो अभिसत्त्वा सहोजाजेत्रमिन्द्रर्थमातिशगोवित। गोत्रविदं गोविदं वज्रबाहुं जयन्तमजमप्रमृडन्तमोजसा। इमगुं सजातानुवीरयत्वमिन्द्रगुं सखायो अनुसुगुं रपत्वम्। अभिगोत्राणि सहसागाहमानोदयो वीरः शतमन्युरिन्द्रः। दुष्यवनः प्रतनाखाडयिद्योऽस्माकगुंसेनावतु प्रयत्सु। इन्द्र आसान्नेता बृहस्पतिर्दक्षिणाजयः पुरयेतु सोमः। देवसेनानामभिवञ्जतीनां जयन्तीनां मरुतो जन्त्वब्रह्म। इन्द्रस्य विष्णो वरुणस्य राज्ञ आदित्यानां मरुतागुं श्रद्धौ ब्रह्म। महामनसामुवनच्यवानां गोखो देवानां जयतामुदस्तात्। उद्धरिकयमघवन्नायुधान्यसत्त्वनामामकानां मनागुंसि। उद्वृत्रहन्वाजिनां वाजिनान्युत्रधानां जयतां जन्तु गोखाः। अस्माकमिन्द्रः समृते कुतुलेकस्माकञ्जायिकवस्ता जयन्तु। अस्माकं वीरा उत्तरे भवन्तु स्मा देवावताः वेखु। अमीखाञ्चित्तं प्रतिलोभयन्ति गृहाणाङ्गान्यपि वेपरेः। अभिप्रेहि निर्दहारिसु शोकैरन्धेनामित्रा समसा सजन्ताम्। अवसृष्टा परापतसर्भ्ये ब्रह्मसगुंसिते गच्छामित्रान् प्रपद्य स्वमामीखाञ्चनोच्छिकः। प्रेता जेता नरेन्द्रो वः शर्म जच्छतु। उग्रावः सन्तु बाहवो नादृख्या यथासत। असौजासेनामरुतः परेकामपेति नोजसा स्पर्धमाना। ताङ्गूहत तमसा पव्रतेन जतामि अन्योन्यन्न जानन्न। यत्र बाणाः सम्पतन्ति कुमाराभिशिखा इव। तन्न इन्द्रो बृहस्पतिरतिः शर्म जच्छतु विश्वाः शर्म जच्छतु। मर्माणि ते वर्मणाच्छादयामि सोमस्वाराजामृतेनानुवस्ताम्। पुरोर्वरीयो वरुणस्ते कृणोतु जयन्तन्त्वानुदेवा मदन्तु। हरिः ओं मा विभ्राट् बृहत्पिबतु सोम्यं मद्वायुर्दध्यज्ञपतावविरुतम्। वातजूतो जो अभिरक्षति त्वना प्रजाः पुपोखपुरुधाभिराजति। उदुत्यञ्जातवेदसन्देवं वहन्ति केतवः दृशे विश्वाय सूर्यम्। जेनापावकचक्षुषापुरण्यन्तञ्जना अनु त्वं वरुण पश्यसि। दैव्यावध्वर्जुवागतगुंरथेन सूर्यत्वज मध्वाजज्ञगुं समञ्जाथे। तं प्रत्नथायं वेन चित्रं देवानां। तं प्रत्नथा पूर्वथा विश्वथेमथा ज्येष्ठतातिम्बरहि खदगुं स्वर्विदम्। प्रतीचीनं व्रजनन्दो हसे धुनिमासुञ्जयन्तमनुया सुवर्धसे। अयं वेन शोधयत् पृषिगर्भा ज्योतिर्जरायूरजसो विमाने। इममपागुं सङ्गमे सूर्यस्य सुन्नविभ्रामति भीरिहन्ति। चित्रं देवानामुदगादनीकं चक्षुर्मित्रस्य वरुणस्याग्नेः। आप्राद्या वा पृथिवी अन्तरिक्षगुं सूर्यात्मा जगदत्सुवश। आन इडाभिर्विदतेषु षष्टि विश्वानरः सविता देव एतु। अपि यथा जुवानो मत्सथानो विश्वं जगदभिपित्वे मनीखा। जदद्य कच्च वृत्रहन्नुदगा अभि सूर्य सर्वं तदिन्द्र ते वशे। तरणिर्विश्वदर्शतो ज्योतिःकृतसि सूर्य विश्वमाभासि रोचनम् तत्सूर्यस्य देवत्वं तन्महित्वं मदयाकर्तोर्विततगुं सञ्जभार जतेदयुक्तारितः सदस्थादाद्रात्री वासस्तनुते सिमस्मै तन्मित्रस्य वरुणस्याभिचक्षे सूर्यो रूपं कृणुते द्योरूपस्थे अनन्तमन्यदृसदस्य पाजः कृष्णमन्यद्धरितः सम्भरन्ति बणमहा असि सूर्यबडादित्यमहा असि महस्ते सतो महिमापनसतेद्धा देव महा असि वट्सूर्यस्रवसा महा असि सत्रादेव महा असि मन्ना देवा नाम सूर्यः पुरोहितो विभुज्योतिरदाभ्यं श्रायन्तैव सूर्यं विश्वेदिन्द्रस्य भक्षत वसूनि जाते जनमान ओजसा प्रतिभागन्नदीधिम अद्या देवा उदिता सूर्यस्य निरगुंहसः पिपृतान्निरपद्यात् तन्नो मित्रो वरुणो मामहन्तामदितिः सिन्धुः पृथिवी उतद्यौः आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यं च हिरण्येन सविता रथेना देवो जाति भुवनानि पश्यन्। हरिः ॐ मा ॐ भूः ॐ भुवः ॐ स्वः ॐ नमस्ते रुद्रमन्यवौतोतैकवे नमः बाहुभ्यामुतते नमः जाते रुद्रशिवातनूरघोरा पापकाशिनी तया नस्तन्वाशन्तमया गिरिशन्ताभिचाकुषीः जामिकुं गिरिशन्तास्ते बिभर्षस्तवे शिवाङ्गिरिधृताङ्गुरुमाहि पुंसीः पुरुषं जगत् शिवेन वचसा त्वा गिरिसाक्षा वदामसि यथा नः सर्वमिज्जगदैष्मगुं सुमना असत अद्य वोचदधिवक्ता प्रथमो देभ्यो विगक अहिश्च सर्वाञ्जं भयं सर्वाश्च जातु धान्यो धराचीः परासुव असौ च स्ताम्रो अरुणौ तु बभ्रुः सुमङ्गलः ये चैनगुं रुद्राभितो दिक्षुश्रिताः सहस्रसो वैखागुं हेड ईमहे असौ चोपसर्पति नीलग्रीवो विलोहितः उतैनङ्गोपादृश्रन्नदृश्रन्नुदहार्जः सदृष्टो मृडयाति नः। नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुखे अथो ये अस्य सत्त्वानोहन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्त्वमुभयोराट्न्योर्याम जास्यते हस्तैकवः पराता भगवो वप विजयन्धनुः कपर्दिनो विशल्यो बाणवा उत अनेशन्नस्य जायिकवा पुरस्य निखङ्गतिः जाते हेतिर्मीडुष्टमास्ते बभूवते धनुः तयास्मान् विश्वतस्वमैक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान् विरक्तु विश्वतः अथो चैकदुस्तवारे स्मन्निधेहितम् अवतत्य धनुष्टगुं सहस्राक्षशते कुदे निशीर्षशल्यानां मुखा शिवो नः सुमना भव नमस्तायुधायाना तथाय दृष्टवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने मानो महान्तमुतमानोर्भगमानोक्षन्तमुतमानोक्षितं मा मानो वधीः वितरं मोदमातरं मानः प्रियास्तन्वो रुद्रलीरिखः मानस्तोके तनये मान आयुखिमानो गोकुमानो स्वीकुरीरिखः मानो वीरान् रुद्रभामिनो मधीर्हविकमन्तः सदमित्वा हवामहे। नमो हिरण्यबाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः शक्पिञ्जराय तुकीमते पथीनां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो बभ्लुषाय व्याधिनीनां पतये नमो नमो भवस्य हिते जगतां पतये नमो नमो रुद्राय ततायिने क्षेत्राणां पतये नमो नमः सूताय हन्तेवनानां पतये नमो नमो रोहिताय स्तपते वृक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृताय औषधीनां पतये नमो नमो मन्त्रिणे वाणिज्यकक्षाणां पतये नमो नम उच्चैर्गोखाय क्रन्दयते पत्नीनां पतये नमो नमः कृत्स्नाय तया धावते सत्त्वनां पतये नमो नमः सहमानाय निव्याधिनाभ्याधिनीनां पतये नमो नमो निखङ्गिणे ककुहाय स्तेनानां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमो वञ्चते परिवञ्चते सायूनां पतये नमो नमो निखङ्गिणे कुतिमते तस्कराणां पतये नमो नमः श्रीकायिभ्यो जिघापुंसभ्यो मुष्णतां पतये नमो नमो सिमद्भ्यो नक्तञ्चरद्भ्यो विकृन्तानां पतये नमः नमो शृणीकिणे गिरिचराय कुलुञ्चानां पतये नमो नम इखुमद्भ्यो धन्वायिभ्यश्च वो नमो नम आतन्वानेभ्यः प्रतिददानेभ्यश्च वो नमो नम आयच्छद्भ्यो सर्भ्यश्च वो नमो नमो विसृजद्भ्यो विद्यद्भ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः शयानेभ्य आसीनेभ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो स्वेभ्यो स्वपतिभ्यश्च वो नमो नम आभ्यादिनीभ्यो विविद्यन्तीभ्यश्च वो नमो नम उगणाभ्यस्त्रिगुंहतीभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो भ्रातेभ्यो भ्रातपतिभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमो रथिभ्यो अरथेभ्यश्च वो नमो नमः क्षत्रिभ्यः सङ्ग्रहीतृभ्यश्च वो नमो नमो महद्भ्यो अर्भकेभ्यश्च वो नमः। नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमो निखादेभ्यः पुञ्जिष्ठेभ्यश्च वो नमो नमः स्वनिभ्यो मृगयुभ्यश्च वो नमो नमः श्वभ्यः स्वपतिभ्यश्च वो नमो नमो भवाय चतुराय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च विप्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च शिपिविष्टाय च नमो मेजुष्टमाय चेकुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च बर्हीयसे च नमो वृद्धाय च सवृधे च नमोऽग्र्याय च प्रथमाय च नम आशवे चाजिराय च नमः शीघ्र्याय च शीव्याय च नम ऊर्म्याय चावस्वन्याय च नमो नादेयाय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय चापरजाय च नमो मध्यमाय चापगल्भाय च नमो जगन्याय च बुधन्याय च नमः सोभ्याय च प्रतिसर्जाय च नमो जाम्याय च क्षेम्याय च नमः श्लोक्याय चावसान्याय च नम उर्वर्जाय च खल्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिस्रवाय च नम आशुखेणाय चासुरथाय च नमः शूराय चावभेदिने च नमो बिल्मिने च कवचिने च नमो वर्मिणे च वरूथिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय चाहनन्याय च नमो तृष्णवे च प्रमृषाय च नमो निखङ्गिणे चेकुनिमते च नमस्तीक्ष्णे कवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पत्याय च नमः काट्याय च नीप्याय च नमः गुल्याय च सरस्याय च नमो नादेयाय च वैशन्ताय च नमः कूप्याय चावट्याय च नमो वीध्र्याय च तप्याय च नमो मेघ्याय च विद्युत्याय च नमो वर्ख्याय चावर्ख्याय च नमो वात्याय च रेख्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः शङ्गवे च पशुपतये च नम उग्राय च भीमाय च नमो ग्रेवधाय च दूरेवधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः पार्जाय चावार्जाय च नमः प्रतरणाय चोत्तरणाय च नमस्तीर्थ्याय च कूल्याय च नमः शक्त्याय च फेन्याय च नमः सिकत्याय च प्रवाहजाय च नमः किगुंशिलाय च क्षयणाय च नमः कवर्दिने च पुलस्तये च नम इरण्याय च प्रपथ्याय च नमो व्रज्याय च गोष्ठ्याय च नमस्तल्प्याय च गेहजाय च नमो हृदजाय च निवेक्याय च नमः काट्याय च गह्वरेष्ठाय च नमः सुख्याय च हृत्याय च नमः पागुंसव्याय च रजस्याय च नमो लोप्याय चोलभ्याय च नम ऊर्व्याय च सूर्व्याय च नमः पर्णाय च पर्णसदाय च नम उद्गुरमाणाय च विघ्नते च नम आखिदते च प्रखिदते च नम इकुकृभ्यो धनुकृभ्यश्च वो नमो नमो वः गिरिकेभ्यो देवानागुंहृदयेभ्यो नमो विचिन्वत्केभ्यो नमो विक्षिणत्केभ्यो नम आनिर्तेभ्यः द्रापे अन्धसस्पते दरिद्रनीललोहित आसां प्रजानामेघां पशूनां मा भेर्मारोङ्मोचनः किञ्चना ममत इमा रुद्राय तपसे कपर्दिने क्षयद्वीराय प्रभरामहे मतीः यथा शमशद्विपदे चतुपदे विसम्पुसङ्ग्रामे अस्मिन्ननातुरम् जाते रुद्रशिवा तनूः शिवा विश्वाहा वेगजी शिवा ऋतस्य वेगजी तया नो मृडजीवसे परिनो रुद्रस्य हेतिर्वृणक्तु परिते कस्य दुर्मतिरघायोः अवस्थिरामगवद्यस्तनुपमेढ्वस्तोकाय तनयाय मृड मे दुष्टमशिवतम शिवो नः सुमना भव परमे वृक्ष आयुधन्निधाय कृत्तिं वसान आजरपि नाकं बिभ्रदागै विकिरिद्रविलोहित नमस्ते अस्तु भगवः जाते सहस्रगुं हेतयोन्यमस्मन्निव बन्धुताः सहस्राणि सहस्रसो बाहोस्तवहेतयः तासामीशानो भगवः परासीना मुखाकृति असङ्ख्याता सहस्राणि जे रुद्रादिभूम्यां तेकागुं सहस्रयोजने वदन्वानि तन्वसि अस्मिन् मात्यर्णमेऽन्तरिक्षे भवा अधि तेकागुं सहस्रयोजने वदन्वानि तन्वसि नीलग्रीवाः शितिकण्ठादिवगुं रुद्रा उपश्रिताः तेकागुं सहस्रयोजने वदन्वानि तन्वसि नीलग्रीवाः शितिकण्ठाः सर्वाधः क्षमाचराः तेकागुं सहस्रयोजने वदन्वानि तन्वसि ये वृक्षे कुसपिञ्जरा नीलग्रीवा विलोहिताः। तेकागुंसहस्रयोजने वदन्वानि तन्वसि ये भूतानामधिपतयो विशिखासः कपर्दिनः तेकागुंसहस्रयोजने वदन्वानि तन्वसि ये पथां पतिरक्षय ऐलकृदायुर्जुधः तेकागुंसहस्रयोजने वदन्वानि तन्वसि ये तीर्थानि प्रचरन्ति श्रिकाहस्तानि खङ्गिणः तेकागुंसहस्रयोजने वदन्वानि तन्वसि येन्ये कुविद्यन्ति पात्रे कुपिबतो जनान्न तेकागुंसहस्रयोजने वदन्वानि तन्वसि य एतावन्तश्च भूयागुंसश्च दिशो रुद्राभितस्थिरे तेकागुंसहस्रयोजने वदन्वानि तन्वसि नमोऽस्तु रुद्रेभ्यो ये दिविजेखाम्बर्कमिकवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोतीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु ते जन्त्विमोजुषनो देष्टितमेकाञ्जम्भे दद्मः नमोऽस्तु रुद्रेभ्यो जेन्तरिक्षे जेकाम्बादैकवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोतीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु ते जन्त्विमोजुषनो देष्टितमेकाञ्जम्भे दद्मः नमोऽस्तु रुद्रेभ्यो जे पृथिव्यां जेखामन्नमिकवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोतीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु ते जन्त्विमोजुषनो द्वेष्टितमेकाञ्जम्भे दद्मः। हरिः ओं मापयकुं सोमव्रते तव मनस्तनौ कुपिव्रतः प्रजावन्तः सचेमहि एकते रुद्रभागः सहस्राम्बिकया तञ्जुगसु स्वाहैकते रुद्रभाग आकुस्ते पशुः अवरुद्रमदीमः जपदेवन्त्र्यम्बकम् यथा नो वस्य संस्कर्द्यथानः श्रेयसस्कर्द्यथानोऽभ्यवसाययात् वेकजमसि वेकजङ्गवेश्वाय पुरुषाय वेकजं मा सुखं मेखाय मेख्यै त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनं मा उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् त्र्यम्बकं जजामहे सुगन्धिं पतिवेदनं मा उर्वारुकमिव बन्धनादितो मुक्षीयमामुतः एतते रुद्रावसन्तेन परो मूजवतोतीः अवततधन्वापिनाकावशः कृतिवासा अहिपुंसन्नः शिवोतीः त्रायुखञ्जमदग्नेः कश्यपस्य त्रायुखं मा यद्देवे कुत्रायुखं तन्नो अस्तु त्रायुखं मा शिवो नामासि स्वदितिस्ते पिता नमस्ते अस्तु मामाहि पुंसीः निवर्तयाम्यायुकेन्नाद्याय प्रजननाय राय स्पोकाय सुप्रजास्त्वाय सुवीर्याय। हरिः ओं मा उग्रश्च भीमश्च ध्वान्तश्च धुनिश्च सासवाश्चाभिवाच विक्षिपः स्वाहा अग्निगुं हृदयेनाशनिगुं हृदयाग्रेण पशुपतिं कृष्णहृदयेन भवञ्जग्ना सर्वं मतस्नाभ्यामीशानं मन्युना महादेवमन्तः प्रसभ्येनो ग्रन्देवं वदिष्णुना वसिष्ठहनुः शिङ्गीनिकोश्याभ्यां उग्रं लोहितेन मित्रगुं सौव्रतेन रुद्रं दौर्व्रत्येनेन्द्रं प्रक्रीडेन मरुतो बलेन साध्यान् प्रमुदा भवस्य कण्ठ्यगुं रुद्रस्यान्तः पार्श्व्यं महादेवस्य चक्रशर्वस्य वनिष्ठुः पशुपतेः पुरीतत लोमभ्यः स्वाहा त्वचे स्वाहा लोहिताय स्वाहा मेदोभ्यः स्वाहा मागुंसेभ्यः स्वाहा स्नावभ्यः स्वाहा स्थभ्यः स्वाहा मज्जभ्यः स्वाहा रेतसे स्वाहा पायवे स्वाहा आयासाय स्वाहा प्रायासाय स्वाहा संन्यासाय स्वाहा वियासाय स्वाहोद्यासाय स्वाहा शुचे स्वाहा शोचते स्वाहा शोचमानाय स्वाहा शोकाय स्वाहा तपसे स्वाहा तप्यते स्वाहा तप्यमानाय स्वाहा तप्ताय स्वाहा घर्माय स्वाहा निकृत्यै स्वाहा प्रायश्चित्यै स्वाहा भेखजाय स्वाहा जमाय स्वाहान्तकाय स्वाहा मृत्यवे स्वाहा ब्रह्मणे स्वाहा ब्रह्महत्यायै स्वाहा विश्वेभ्यो देवेभ्यः स्वाहा द्यावा पृथिवीभ्यागुं स्वाहा। हरिः ओं मा वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसितिश्च मे दीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे स्रवश्च मे श्रुतिश्च मे ज्योतिश्च मे स्वश्च मे जज्ञेन कृपन्तां मा प्राणश्च मे पानश्च मे व्यानश्च मे सुश्च मे चित्तं च म आदीतं च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे दक्षश्च मे बलं च मे जज्ञेन कृपन्तां मा ओजश्च मे सहश्च म आत्मा च मे तनुश्च मे शर्म च मे वर्म च मेऽङ्गानि च मे स्थीनि च मे परुगुंसि च मे शरीराणि च म आयुश्च मे जरा च मे जज्ञेन कल्पन्तां म ज्येष्ठ्यं च म आधिपत्यं च मे मन्युश्च मे भामश्च मे मश्च मे मश्च मे जेमा च मे महिमा च मे परिमा च मे प्रतिमा च मे वर्खिमा च मे द्रागिमा च मे वृद्धं च मे वृद्धिश्च मे जज्ञेन कल्पन्तां म सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे विश्वं च मे महश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिख्यमाणं च मे। सूक्तञ्च मे सुकृतञ्च मे जज्ञेन कल्पन्तां मा ऋतञ्च मे मृतञ्च मे यक्ष्मञ्च मे नामयश्च मे जीवातुश्च मे दीर्घायित्वञ्च मे नमित्रञ्च मे भयञ्च मे सुखञ्च मे शयनञ्च मे सुखाश्च मे सुदिनञ्च मे जज्ञेन कल्पन्तां मा जन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे सूश्च मे प्रसूश्च मे सीरञ्च मे लयश्च मे जज्ञेन कल्पन्तां मा शञ्च मे मयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भगश्च मे द्रविणञ्च मे भद्रञ्च मे श्रेयश्च मे वसीयश्च मे जशश्च मे जज्ञेन कल्पन्तां मा ऊर्क च मे सूनृता च मे पयश्च मे रसश्च मे घृतञ्च मे मधु च मे सग्धिश्च मे सपीतिश्च मे कृखिश्च मे वृष्टिश्च मे चैत्रञ्च म औद्वितीयञ्च मे जज्ञेन कल्पन्तां मा रयिश्च मे रायश्च मे पुष्टञ्च मे पुष्टिश्च मे विभुच मे प्रभुच मे पूर्णञ्च मे पूर्णतरञ्च मे कुयवञ्च मे क्षितञ्च मे नञ्च मे सुच मे जज्ञेन कल्पन्तां मा वित्तञ्च मे वेद्यञ्च मे भूतञ्च मे भविष्यच्च मे सुखञ्च मे सुपत्यञ्च म ऋद्धञ्च म ऋद्धिश्च मे क्लृप्तञ्च मे क्लृप्तिश्च मे मतिश्च मे सुमतिश्च मे जज्ञेन कल्पन्तां मा व्रीहयश्च मे जवाश्च मे माखाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे प्रियङ्गवश्च मे णवश्च मे श्यामाकाश्च मे नीवाराश्च मे गोधूमाश्च मे मसूराश्च मे जज्ञेन कल्पन्तां मा अश्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यञ्च मे यश्च मे श्यामञ्च मे लोहञ्च मे सीसञ्च मे त्रभुच मे जज्ञेन कल्पन्तां मा अग्निश्चम आपश्च मे वीरुदुष्टमौपदेश्च मे कृष्णपच्याश्च मे कृष्णपच्याश्च मे ग्राम्याश्च मे पशव आरण्याश्च मे वित्तञ्च मे वित्तिश्च मे भूतञ्च मे भूतिश्च मे जज्ञेन कल्पन्तां मा वसु च मे वसतिश्च मे कर्म च मे सतिश्च मे अर्थश्च म एमश्च म इत्या च मे गतिश्च मे जज्ञेन कल्पन्तां मा अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे ऊखा च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे जज्ञेन कल्पन्तां मा मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे धाता च म इन्द्रश्च मे तुष्टा च म इन्द्रश्च मे मरुतश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे जज्ञेन कल्पन्तां मा पृथिवी च म इन्द्रश्च मेऽन्तरिक्षं च म इन्द्रश्च मे द्यौश्च म इन्द्रश्च मे समाश्च म इन्द्रश्च मे नक्षत्राणि च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे जज्ञेन कल्पन्तां मा अगुंसुश्च मे रश्मिश्च मे दाभ्यश्च मे धिपतिश्च म उपागुंसुश्च मे अन्तर्जामश्च म इन्द्रवायवश्च मे मैत्रावरुणश्च म आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थी च मे जज्ञेन कल्पन्तां मा आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च म इन्द्राग्निश्च मे महावैश्वदेवश्च मे मरुत्वतीयाश्च मे निक्तेवल्यश्च मे सावित्रश्च मे सारस्वतश्च मे पात्नीवतश्च मे हारियोजनश्च मे जज्ञेन कल्पन्तां मा स्रुचश्च मे चमसाश्च मे वायव्यानि च मे द्रोणकलशश्च मे ग्रावाणश्च मे दिकवणे च मे पूतवृच्च म आदवनीयश्च मे वेदिश्च मे बर्हिश्च मे वभृतश्च मे स्वगाकारश्च मे जज्ञेन कल्पन्तां मा अग्निश्च मे घर्मश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मे स्वमेधश्च मे पृथिवी च मे दितिश्च मे दितिश्च मे द्यौश्च मेऽङ्गुलयः सक्परयो दिशश्च मे जज्ञेन कल्पन्तां मा व्रतञ्च मरितवश्च मे तपश्च मे संवत्सरश्च मे होरात्रे ऊर्वशी मे बृहद्रथन्तरे च मे जज्ञेन कल्पन्तां मा एका च मे तिस्रश्च मे तिस्रश्च मे पञ्च च मे पञ्च च मे सप्त च मे सप्त च मे नव च मे नव च म एकादश च म एकादश च मे त्रयोदश च मे त्रयोदश च मे पञ्चदश च मे पञ्चदश च मे सप्तदश च मे सप्तदश च मे नवदश च मे नवदश च म एकविंशतिश्च म एकविंशतिश्च मे त्रयोविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे नवविंशतिश्च म एकत्रिंशच्च म एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे जज्ञेन कल्पन्तां मा चतस्रश्च मे ष्टौ च मे ष्टौ च मे द्वादश च मे द्वादश च मे षोडश च मे षोडश च मे विंशतिश्च मे विंशतिश्च मे चतुर्विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे जज्ञेन कल्पन्तां मा त्र्यविश्च मे त्र्यवी च मे दित्यवाट् च मे दित्यौही च मे पञ्चाविश्च मे पञ्चावी च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्जवाट् च मे तुर्जौही च मे जज्ञेन कल्पन्तां मा पष्टवाट् च मे पष्टौही च मोक्षा च मे वशा च मरिगवश्च मे वेहश्च मे नड्वाश्च मे धेनुश्च मे जज्ञेन कल्पन्तां मा वाजाय स्वाहा प्रसवाय स्वाहा बीजाय स्वाहा क्रतवे स्वाहा वसवे स्वाहा अर्पतये स्वाहा नेमुग्धाय स्वाहा मुग्धाय वेनगुंसिनाय स्वाहा वेनगुंसिनान्त्यायन स्वाहान्त्याय भुवनाय स्वाहा भुवनस्य पतये स्वाहाधिपतये स्वाहा प्रजापतये स्वाहा इयं ते राणमित्राय जनतासि च मन ऊर्जे त्वा वृष्टि त्वा प्रजानां त्वाधिपत्याय। आयुर्जज्ञेन कल्पतां प्राणो जज्ञेन कल्पतां चक्षुर्जज्ञेन कल्पतां श्रोत्रं जज्ञेन कल्पतां वाक् जज्ञेन कल्पतां मनो जज्ञेन कल्पताम् आत्मा जज्ञेन कल्पतां ब्रह्मा जज्ञेन कल्पतां ज्योतिर्जज्ञेन कल्पता गुंस्वर्जज्ञेन कल्पतां विष्णुं जज्ञेन कल्पतां जज्ञो जज्ञेन कल्पतां स्तोमश्च जजुश्चरित्यसाम च प्रियच्चरथन्तरं च स्वर्देवा अगन्मामृता अभूम प्रजापतेः प्रजा अभूमपेट् स्वाहा। हरिः ओं मारिचं वाचं प्रपते मनोजजुः प्रपते साम प्राणं प्रपते चक्षुः श्रोत्रं प्रपद्ये वागोजः सौजो मयि प्राणापानौ जन्मे छिद्रं चक्षुषो हृदयस्य मनसो वाचि तृण्णं बृहस्पतिर्मे तद्दधातु शन्नो भवतु भुवनस्य जस्पतिः भूर्भुवः स्वः। गायत्री मन्त्रः। कया नश्चित्रा भुवदूति सदा वृतः सखा कया सचिष्ठया वृता कस्त्वा सत्यो मदानामगुंष्टो मत्सदन्दसः दृढाचिदारुजे वसु अभिगुणः सखीनामविता चरित्रीणाम शतं भवास्यूतिभिः कया स्वन्न ऊत्यापि प्रमन्दसे वृखन्न कया स्तोतृभ्य आभर इन्द्रो विश्वस्य राजति शन्नो असु द्विपदे शञ्च दुःपदे शन्नो मित्रः शं वरुणः सन्नो भवत्वर्जमा सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रमः शन्नो वातः पवतागुं शन्नस्तपतु सूर्यः शन्नः कनिकृतदेवः पर्जन्यो अभिवर्खतु अहानिशं भवन्तु नः शगुं रात्रिः प्रतिदीयताम् शन्न इन्द्राग्नि भवतामवोभिः शन्न इन्द्रा वरुणा रातहव्या शन्न इन्द्रा भूखणा वाजसातौ शमिन्द्रा सोमा सुविताय संयोः शन्नो देवीरविषय आपो भवन्तु पीतये शञ्जोरविस्रवन्तु नः स्योना पृथिविनो भवानिरक्षरा निवेशनि जच्छानः सर्मसप्रथाः आपो हिष्ठामयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे यो वः शिवतमो रसस्तस्य भाजयते हनः उशतीरिव मातरः तस्मा अरङ्गमामवोचस्य क्षयाय जिन्वत आपो जन यथा जनः द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोखदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि धृते त्रिगुंहमा मित्रस्य मा चक्षुषा सर्वाणि भूतानि समीक्षन्तां मा मित्रस्याहं चक्षुषा सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुषा समीक्षामहे धृते त्रिगुंहमा जोक्ते सन्दृशि जीव्या संजोक्ते सन्दृशि जीव्या सम्मा नमस्ते हरसे शोचिखे नमस्ते अस्वर्चिखे अन्यास्ते अस्मत्तपन्तु हेतयः पावको अस्मभ्यगुं शिवो भव नमस्ते अस्तु विद्युते नमस्ते स्तनैद्नवे नमस्ते भगवन्न सुजतः स्वः समीहसे यतो यतः समीहसे ततो नो अभयं कुरु शन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुमित्रिया न आप ओखदयः सन्तु दुर्मित्रियास्तस्मै सन्तु जोष्मान् द्वेष्टिजञ्च वयं विद्मः तच्चक्षुर्देवहितं पुरस्ताच्छुक्रमुच्चरत पश्येम शरदः शतं जीवेम शरदः शतगुं शृणुयाम शरदः शतं प्रब्रवाम शरदः शतमदीनाः स्याम शरदः शतं भूयश्च शरदः शतात्। हरिः ओं मा स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ पयः पृथिव्यां पय ओखधीगुपयो दिव्यन्तरिक्षे पयोधाः पयस्वतीः प्रदिशः सन्तु महजम्म। ॐ विष्णोरराटमसि विष्णोः स्रप्त्रेस्थो विष्णोः स्यूरसि विष्णोर्ध्रुवोऽसि वैष्णवमसि विष्णवे त्वा। ॐ अग्निर्देवता वातो देवता सूर्यो देवता चन्द्रमा देवता वसवो देवता रुद्रा देवता दित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता। ॐ सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः। भवे भवे नाति भवे भवस्व मां भवोद्भवाय नमः। वामदेवाय नमो ज्येष्ठाय नमः। श्रेष्ठाय नमो रुद्राय नमः। कालाय नमः। कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः। सर्वभूतदमनाय नमो मनोन्मनाय नमः। अघोरेभ्यो दघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो मा। ॐ शिवो नामास्वदिति सेविता नमस्ते अस्तु मामाहि पुंसीः। निवर्तयाम्यायुखेन्नाद्याय प्रजननाय राय स्पोकाय सुप्रजास्त्वाय सुवीर्याय। ॐ विश्वानि देव सवितर्दुरितानि परासुव जलभद्रन्तन्न आसुव। ॐ द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोखधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि। ॐ सर्वेषां वा एकवेदानागुं रसो यत्साम सर्वेषामेवैनामेतद्वेदानागुं रसेनाभिकिञ्चति। ॐ शान्तिः शान्तिः शान्तिः। सुशान्तिर्भवतु। सर्वारिष्टशान्तिर्भवतु। यदक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव। प्रसीद परमेश्वर, प्रसीद जगदीश्वर। अनेन कृतेन श्रीरुद्राभिषेककर्मणा श्रीभवानी शङ्कर महारुद्रः प्रीयतां न मम। ॐ श्री शाम्ब सदाशिवार्पणमस्तु।